जय श्रीमन्नारायण नमामिश्वरं सचिदानन्दरूपं लसत्कुण्डलं गोकुले ब्राजमनं नमामीश्वरं सचिेदानन्दरूपं लसत्कुण्डलं गोकुले ब्राजमनम् यशोदाभियो लोक लाधवमानम् परामृष्टमत्यन्ततो धृत्यगोप्या यशोदाभियो लोक लाधवमानम् परामृष्टमत्यन्ततो धृत्यगोप्या ऋतन्तं मुहुर्णेतयुग्मं रुजन्तम् कराम्भोजयुग्मेन सातङ्कनेत्रम् रुदन्तं मुहुर्नेत्मा युग्मं रुजन्तं कराम्बोजयुग्मेन सातङ्कनेत्रम् मोहश्वासकं पात्रे रेखाङ्कण्ठ स्थित ग्रैव भक्तिबद्धम् मोहश्वासकम्पातेरे काङ्कण्ठा स्थितग्रैव दामोदरं भक्तिबद्धम् इति दृक् स्वलीला वीरानन्दकुण्डे स्वघोषं निमज्जन्तमध्यापयन्तम् इति दृक्स्वलीला स्वघोशं निमज्ज्यन्तमाख्यापयन्तम् तदीयशितग्नेशो भक्तर्जितत्वं पुनः प्रेमतस्तं च वृत्तिवन्दे तदीयशितग्नेशो भक्तर्जितत्वम् पुनः प्रेमतस्संशता वृत्तिवन्दे वरं देवमोक्षं नामोक्षावदिम्बा न चान्यं वृणेऽहं वारे षदपिहा वरं देवमोक्षं नामोक्षाम्वदिम्बा न चान्यं वृणेऽहं वरे षडपिहा इदं देव पूर्णाद गोपालबालम् सदा मे मनस्यामि रस्तान्तिमन्यै इदं देवपूर्णाद गोपालबालम् सदा मे मनस्यामि रस्तान्तिमन्यै इदं ते मूकाम्बोजमत्यन्तनीलै ऋतं कुण्डलैस्तेक्मा रक्तैश्च गोप्या इदं ते मुकाम्बोजमत्यन्तनीलैः ऋतं कुण्डलैस्तेक्मा रक्तैश्च गोप्या मोहश्चुम्बितं बिम्बरक्तादरं मे मनस्याविरास्ता मालं लक्षलाभैः मुहश्चुम्बितं बिम्बरक्तादरं मे विरास्तामालं लक्षलाघै नमो देव दामोदरनन्तविष्णो प्रसीदप्रभोदुकजलाब्धिमग्नं नमो देव विष्णो, प्रसीदप्रबोदोकजलाब्धिमग्नं कृपा दृष्टिवृष्ट्याति दिनं बतानु गृहानि शमाग् मेदाक्षी दृष्ट्या कृपा दृष्टिवृष्ट्याति दिनं बतानो गृहानि शमाज्ञ मेदाक्षीदृश्या कुबेरात्मजौ बदमुतैव यत्त्वा त्वया मोचितौ बदबाजो कृतौ च कुबेरात्मजौ बद्धमुतैव यत्त्वा त्वया मोचितौ भक्ते कृतौ च कुबेरात्मजौ बदमुतैव यत्त्वा त्वया मोचितौ भक्ते भजौ कृतौ च कुबेरात्मजौ बद्धमुतैव यत्त्वा त्वया मोचितौ भक्ते भजौ कृतौ च तथा प्रेमभक्तिं स्वानामोक्षगृहो मे स्ति दामोदरेहा तथा प्रेमभक्तिं स्वकामि नमोक्षे गृहो मेऽस्ति दामोदरिः नमस्ते स्तु दाम्ने स्तोर दीप्तिदाम्ने त्वदीयो विश्वस्य दाम्ने नमस्ते स्तु दाम्ने स्तोर दाम्ने त्वदीयो विश्वस्य धाम्ने नमो राधिकायै त्वा दीया प्रियायै नमोऽणन्तलीलाय देवायतो नमो राधिकायै त्व दीया प्रियायै नमोऽन्तलीलाय देवायतोभ्यं देवायतोभ्यं जय श्रीमन्नारायण